युर्धनम् सूर्योधनम् वसुः धनमिन्द्रो बृहस्पतिम् वरुणम् धनमश्नुते वैनतेयसोमम् पिब सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनि नो दो न च मासल्यम् कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत्सदा वर्षम् तु ते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि पद्मप्रिये पद्महस्ते पत्मा पद्मालये पद्मगणायताक्षी विश्वक्रिये विष्णुमनोनुकूले त्वत्पादपद्मम् मयि सन्निधत्त्वा या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता सुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हे वकुम्भैः नित्यम् सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेव वनिताम् लोकैकदीमान् पुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैरोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च मम सर्वदा वराम्पुषौपाशमभीतिमुद्राम् करैव हन्तिम् कमलासनस्ताम् बालार्थकोटिप्रतिभाम् त्रिनेत्राम् भजेहमम्बाम् जगदीश्वरिताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्रयम् वके देवी नारायणे नमोऽस्तु ते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीप्रचोदयात्